వెల్కమ్ టు ఈపీజీ పాఠశాల। ఈపీజీ పాఠశాలాయాः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरस्थे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत विभागे आचार्यः अस्मि। इदानीम् अहं नवान्निक महाभाष्ये चतुर्धान्निके नधातुलोप आर्धधातुके इति सूत्रस्य प्रथमं अंशं स्वीकृत्य अध्यापयामि। अस्मिन् नधातुलोप आर्धधातुके इति सूत्रे प्रथम भागे एते मुख्याः अंशाः वर्तन्ते। नधातुलोप आर्धधातुके इति सूत्रस्य अर्थः। सूत्रे धातुपदस्य आर्धधातुकपदस्य च प्रयोजन विवरणम्, आर्धधातुकग्रहणं कुत्र विशेषणमिति विचारः, तत्र आर्धधातुकग्रहणं लोपविशेषणमिति पक्षे कः अर्थः फलति, एवं आर्धधातुकग्रहणं गुणवृद्धिविशेषणमिति पक्षे कः अर्थः फलति, एवं अस्मिन् सूत्रे यङ् यक् क्यवलोपे प्रतिषेधः इति परिगणनं कर्तव्यमिति पूर्वपक्ष प्रदर्शनपर भाष्य निरूपणम्, एवं परिगणनस्य किं प्रयोजनमित्यपि निरूपणं। तत्र एकस्मिन् विषये नुम्मुलोपे परिगणनस्य प्रयोजन प्रदर्शनम्। एते विषयाः अस्मिन् पाठ्यांशे निरूप्यन्ते। नधातुलोप आर्धधातुके इति प्रथमस्य पाठ्यांशस्य उपोद्घातः एवं वर्तते। महाभाष्ये चतुर्धान्निके चतुर्थं सूत्रम् इदं वर्तते। अस्य सूत्रस्य कथं पदच्छेदः इति अनन्तरपाठ्यांशे निरूप्यते। एवं धातुलोपे इत्यत्र कथं समासः कर्तव्यः इत्यपि निरूप्यते। एवं आर्धधातुकग्रहणं धातुलोपे इत्यत्र विशेषणं वा गुणवृद्धिविशेषणं वा इत्यपि अस्मिन् पाठ्यांशे निरूप्यते। एवमेव धातुपदाभावे कः दोषः, आर्धधातुकपदाभावे कः दोषः इत्यपि अस्मिन् पाठ्यांशे निरूप्यते। प्रधानतः यङ् यक् क्यवलोपे प्रतिषेधः इति परिगणनं कर्तव्यमिति यद्वार्तिककारैरुक्तं तत् निरूप्यते।
अर्थात इदं सूत्रं केवलं एतेषु चतुर्षु स्थलेष्वेव प्रवर्तते, नान्यत्र इति परिगणनस्य विशेषः। एवं परिगणनकरणे किं प्रयोजनमित्यपि निरूप्यते। नुम्लोपे स्रिवि अनुबन्धलोपे च अस्य निषेधस्य अप्रवृत्तिरेव परिगणनस्य प्रयोजनमिति उक्त्वा तत्र प्रथमं प्रयोजनं नुम्लोपे अस्य गुणवृद्धि निषेधस्य प्रवृत्त्यभावः अस्मिन् पाठ्यांशे निरूप्यते मया। न धातुलोप आर्धधातुके, न धातुलोपे आर्धधातुके इति पदच्छेदः इको गुणवृद्धि इति सूत्रमनुवर्तते। धातुं लोपयति इति धातुलोपः, तस्मिन् धातुलोपे धात्ववयव लोपनिमित्ते आर्धधातुके परे इकः गुणवृद्धि नस्तः इति सूत्रस्य सामान्यतः अर्थः। लोलुवः इति अस्य सूत्रस्य उदाहरणम्। पुनः पुनः अतिशयेन वा लुनाति इत्यर्थे लूय् छेदने इत्यस्मात् धातोः धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रेण यङ् प्रत्यये लू या इति स्थिते संयङोः इति सूत्रेण धातोः द्वित्वे लू लू या इति जाते ह्रस्वः इति सूत्रेण अभ्यासस्य ह्रस्वे गुणो यङ्लुकोः इति सूत्रेण अभ्यासस्य गुणे लो लू या इति जाते यङन्तात् नन्दिग्रहि पचादिभ्यो ल्यु निन्यचः इति सूत्रेण अच् प्रत्यये लो लू या आ इति जाते अच् प्रत्ययं निमित्तीकृत्य यङोचिच इति सूत्रेण यङ् प्रत्ययस्य लुकि लो लू आ इति जाते इदानीम् अच् प्रत्ययम् आर्धधातुकं निमित्तीकृत्य सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणः प्राप्नोति। परन्तु प्रकृत न धातुलोप आर्धधातुके इति सूत्रेण तन्निषेधात् गुणो न भवति। कथं गुणनिषेधः प्रवर्तते इत्युक्तौ उच्यते अत्र लोलूया इति यङन्तस्य सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञा वर्तते किल, अतः तस्य धातोः अवयवस्य यङः लोपनिमित्ते आर्धधातुके अच् प्रत्यये परे इकः ऊकारस्य गुणनिषेधः प्रकृतसूत्रेण प्रवर्तते। अतः गुणाभावे अचिस्नुधातुभ्रुवां युवोर्यङ् उवङ्गौ इति सूत्रेण उवङ्गादेशे सुबादिकार्ये कृते लोलुवः इति रूपं भवति। अस्मिन् सूत्रे धातुग्रहणस्य प्रयोजनं चिन्त्यते। अस्मिन् सूत्रे धातुपदाभावे न लोप आर्धधातुके इति सूत्रं भवति। लोपे सति आर्धधातुकनिमित्ते
गुणवृद्धि नस्तः इति सूत्रार्थः पर्यवस्यति। तदानीं लविता लवितुम् इत्यत्रापि गुणवृद्धि निषेधः प्रसज्यते। लूयि छेदने इत्यस्मात् धातोः नुल् तृचौ इति सूत्रेण तृच् प्रत्यये आर्धधातुकस्य एड्वलादेः इति सूत्रेण इडागमे लू इत्रु इति जाते वस्तुतः सार्वधातुकार्धधातुकयोः सूत्रेण गुणे लो इत्रु इति जाते एचो यवायावः इति सूत्रेण अवादेशे लवित्रु इति जाते सुबादिकार्ये कृते लविता इति रूपं भवति। एवमेव लवितुमित्यत्र लूयि छेदने इत्यस्मात् धातोः तुमुनुन्वलौ क्रियायां क्रियार्थायाम् इति सूत्रेण तुमुन् प्रत्यये आर्धधातुकस्य एड्वलादेः इति सूत्रेण इडागमे लू इ तुम् इति जाते वस्तुतः अत्रापि सार्वधातुकार्धधातुकयोः सूत्रेण गुणे अवदेशे सुबादिकार्ये कृते लवितुम् इति रूपं भवति। यदि अस्मिन् सूत्रे धातुपदं न निवेश्यते तर्हि लूयि धातोः ञकारस्य हलन्त्यमिति सूत्रेण इत्संज्ञा जाता तस्य लोपः इति सूत्रेण लोपः प्रवृत्तः। अतः अत्रापि लोपस्य वर्तमानत्वात् आर्धधातुकनिमित्त गुणस्य प्रतिषेधे सति लविता लवितुम् इत्यादि रूपाणि न सिद्ध्यन्ति। अतः तद्वारणाय धातुपदम् अवश्यं निवेशनीयम्। धातुपदनिवेशे च धात्ववयव लोपे सति आर्धधातुकनिमित्ते गुणवृद्धि नस्तः इति सूत्रार्थः सम्पन्नः भवति। अत्र धात्ववयवलोपः न जातः। भूवादयो धातवः इति सूत्रेण धातुसंज्ञा विधीयते। सूत्रस्य अयमर्थः क्रियावाचिनः भवादयः धातुसंज्ञाः स्युः इति। धातुसंज्ञायाः प्रवृत्तेः प्रागेव हलन्त्यमिति सूत्रेण इत्संज्ञा लोपश्च प्रवृत्तौ अनन्तरं धातुसंज्ञा प्रवृत्ता। अपि च उपदेशकाले एव इत्संज्ञा इत्यपि वर्तते। एवमपि अनुबंध विनिर्मुक्तस्यैव पदार्थस्य उपस्थितिः इत्यपि वर्तते। अतः प्रथमतः लोपः जातः, धात्ववयवलोपस्तु अत्र न जातः। अतः इदं गुणवृद्धि प्रतिषेध विधायकं सूत्रं लविता लवितुमित्यत्र न प्रवर्तते। गुणप्रवृत्तौ न काचित् अनुपपत्तिः। अतः सार्वधातुकार्धधातुकयोः सूत्रेण गुणे लविता लवितुम् इत्यादि रूपाणि सिद्ध्यन्त्येव, न कोऽपि दोषः। एतद्दोषवारणाय धातुग्रहणम् अवश्यं निवेशनीयम्। अस्मिन् सूत्रे आर्धधातुकपदस्य प्रयोजनं वर्ण्यते। आर्धधातुकपदाभावे न धातुलोपे इत्येव सूत्रं भवति। धात्ववयवलोपे सति इकः गुणवृद्धि नस्तः इति सूत्रस्य अर्थः पर्यवसन्नः भवति। तदानीं रोरवीति इति प्रयोगे त्रिधा बद्धो वृषभो रोरवीति इति वैदिकमन्त्रः, तत्रस्थे रोरवीति इति प्रयोगे अपि प्रकृतसूत्रेण गुणनिषेधः प्रसज्येत। तद्वारणार्थम्
आर्धधातुकपदम् आवश्यकम्। इदानीं विवरणं क्रियते मया। प्रथमतः रोरवीति इति प्रयोगः कथं सम्पन्नः भवति इति मया वर्ण्यते। पुनः पुनः अतिशयेन वा रौति इत्यर्थे रुधातोः धातोरेकाचो हलादेः क्रियासमभिहारे यङ् इति सूत्रेण यङ् प्रत्यये यङोचिचा इति सूत्रेण यङः अनैमित्तिके लुकि संयङोः इति सूत्रेण धातोः द्वित्वे रु रु इति जाते गुणो यङ्लुकोः इति सूत्रेण अभ्यासस्य गुणे रो रु इति जाते यङन्तस्य संयङोः इति सूत्रेण धातुसंज्ञायां वर्तमाने लटि तिप्रत्यये तिप्रत्ययस्य ईडागमे रो रु इति इति जाते धात्ववयव यङः लोपस्य जायमानत्वात् प्रकृतसूत्रेण गुणनिषेधः प्रसज्येत। गुणनिषेधे सति रोरवीति इति रूपं न सिद्ध्येत्। अतः तद्दोषवारणाय आर्धधातुकपदम् अवश्यं निवेशनीयम्। इदं तु अस्माभिः चिन्तनीयं। दोषप्रदर्शनकाले धातुलोपे इत्यत्र धातोः लोपः यस्मिन् सः इति विग्रहः कार्यः इति तु अस्माभिः भावनीयम्। यस्मिन् प्रयोगे धातोः लोपः जातः तत्र गुणवृद्धिनस्तः इति सूत्रार्थः सम्पन्नः भवति। अस्मिन् प्रयोगे धातोः लोपः यङः लोपः जातः इति कृत्वा गुणनिषेधः प्रसक्तः। यदा आर्धधातुकपदं निविष्टं तदानीं धातुलोपे इत्यत्र धातोः लोपः यस्मात् सः धातुलोपः इति एवं विग्रहः कार्यः। यतः तत्र शब्दः वर्तते, आर्धधातुके इति शब्दः वर्तते, अतः एवं विग्रहः क्रियते। एवञ्च अर्थः कथं सम्पन्नः भवति? आर्धधातुकनिमित्ते धात्ववयवलोपे सति एकः गुणवृद्धिनस्तः इति सूत्रार्थः सम्पन्नः भवति। अत्र यङ्लुकः अनैमित्तिकत्वात् नाम किमपि निमित्तम् आधारीकृत्य अप्रवृत्तेः अत्र न धातुलोप आर्धधातुके इति गुणनिषेधः न प्रवर्तते। सार्वधातुकार्धधातुकयोः इति गुणः प्रवर्तते। अतः रो रु इति इत्यवस्थायां गुणे रोरो इति इत्यवस्थायाम् अवादेशे रोरवीति इति रूपं सम्पन्नं भवति। अतः अस्मिन् सूत्रे आर्धधातुकपदम् अवश्यं निवेशनीयम्। न धातुलोप आर्धधातुके इति अस्मिन् सूत्रे आर्धधातुकग्रहणं कुत्र विशेषणमिति विचारः इदानीं क्रियते। लोपविशेषणं वा उत गुणवृद्धिविशेषणं वा इति विचारः। आर्धधातुग्रहणं यदि लोपविशेषणं तर्हि आर्धधातुकनिमित्ते धातुलोपे सति ये गुणवृद्धि प्राप्नुतः ते न भवतः इति सूत्रस्य अर्थः पर्यवसन्नः भवति। आर्धधातुकग्रहणं यदि गुणवृद्धिविशेषणं तर्हि धातुलोपे सति आर्धधातुकनिमित्ते ये गुणवृद्धि प्राप्नुतः ते न भवतः इति सूत्रस्य अर्थः पर्यवसन्नः भवति।
तत्र आर्धधातुकग्रहणस्य लोपविशेषणत्वपक्षे उपेद्धः प्रेद्धः इत्यादावपि आद्गुणः इति सूत्रेणापि गुणः न प्रवर्तेत। कथमिति इदानीं मया विवरणं दीयते। उप इति उपसर्गपूर्वकात् अथवा प्रा इति उपसर्गपूर्वकात् इन्धीदीप्तौ इत्यस्मात् धातोः निष्ठा इति सूत्रेण क्तप्रत्यये उप इन्ध ता इति जाते अनिदितां हलोपधायाः किङ् इति सूत्रेण नकारस्य लोपे उप इद्ध ता इति जाते झषस्तधोर्धोधः इति सूत्रेण तकारस्य धकारे प्रथमधकारस्य झलाञ्जस् झसि इति सूत्रेण जस्त्वेन दकारे उप इद्ध इति जाते। इदानीम् अत्रापि धातुलोपस्य आर्धधातुकनिमित्तस्य धातुलोपस्य जायमानत्वात् अर्थात् अनिदिताम् इत्यादि सूत्रेण न लोपस्य जायमानत्वात् तस्य च लोपस्य आर्धधातुकनिमित्तकत्वात् आद्गुणः इति सूत्रेणापि गुणः न प्रवर्तेत। उपेद्धः प्रेद्धः इत्यादि रूपाणि न सिद्ध्येयुः। आर्धधातुग्रहणं यदि गुणवृद्धिविशेषणं तर्हि अयं दोषः नास्ति। यतः अत्र आद्गुणः इति सूत्रेण क्रियमाणः गुणः आर्धधातुकनिमित्तः न भवति इति कृत्वा अयं निषेधः न प्रवर्तते। उपेद्धः इति रूपं सिद्ध्यत्येव, परन्तु आर्धधातुकग्रहणस्य गुणवृद्धिविशेषणत्वे कुनोपयति इत्यादि रूपाणि न सिद्ध्यन्ति। तथा हि कुनूयी धातोः णिच् प्रत्यये कुनूयु इ इति स्थिते अर्तिह्रीव् लीरी क्नूयी क्ष्माय्यातां पुङ्णौ इति सूत्रेण पुगागमे क्नूयु पु इ इति जाते लोपोव्योर्वलि इति सूत्रेण यकारस्य लोपे कुनूपु इ कुनूपि इति जाते निजन्ताल्लटि कुनूपु इ आ ति इति जाते पुगन्तलघुपदस्य च इति सूत्रेण गुणे कुनोपयति इति रूपं वस्तुतः भवति, परन्तु धातुलोपे सति आर्धधातुकनिमित्ते गुणवृद्धि नस्तः इति यदि सूत्रार्थः वर्ण्यते अत्रापि धातुलोपः सम्पन्नः। लोपोव्योर्वलि इति सूत्रेण वल् निमित्तः यकारलोपः सम्पन्नः इति कृत्वा अत्रापि आर्धधातुकनिमित्तः पुगन्तलघुपदस्य च इति गुणः न प्रवर्तेत, कुनोपयति इति रूपं न सिद्ध्येत्। अतः आर्धधातुकग्रहणं लोपविशेषणमिति पक्षेपि दोषः अस्ति, आर्धधातुकग्रहणं गुणवृद्धिविशेषणमिति पक्षेपि दोषः अस्ति। आर्धधातुकग्रहणं लोपविशेषणं वा उत गुणवृद्धिविशेषणं वा इति पक्षद्वयेपि इष्टापत्तिः प्रदर्शिता भाष्यकारैः एवमुक्तं यथेच्छसि तथास्तु इति। नाम एवं ज्ञायते पक्षद्वयमपि भाष्यकाराणां सम्मतम् इति। तत्र इदं पश्यामः लोपविशेषणत्वपक्षे
आर्धधातुक निमित्ते धातुलोपे सति ये गुणवृद्धि प्राप्नुतः ते न भवतः इति अर्थः यदि वर्ण्यते तर्हि उपेद्धः प्रेद्धः इत्यादौ आद्गुणः इति गुणोपि न संपन्नो भवति इति दोषः दत्तः। वस्तुतः सः दोषः नास्ति। असिद्धं बहिरंगम् अन्तरंगे इति परिभाषयैव सः दोषः वार्यते। अंतरंगे कार्ये कर्तव्ये बहिरंगं कार्यम् अथवा बहिरंगं शास्त्रम् असिद्धं भवति इति तस्याः परिभाषायाः अर्थः। अंतर्भूतानि अंगानि यस्य तद् अंतरंगं, बहिर्भूतानि अंगानि यस्य तत् बहिरंगम् इति सामान्यतः अर्थः। अत्र पूर्वं धातुः साधनेन युज्यते पश्चादुपसर्गेण इति सिद्धान्तम् आधारीकृत्य अयं धातुः प्रथमतः साधनेन तद्बोधकक्तप्रत्ययेन युज्यते, अतः प्रथमतः न लोपः प्रवर्तते। इदानीं गुणवृद्धि प्रतिषेधकं यत् शास्त्रं वर्तते तत् अंतरंगशास्त्रं भवति। अतः अंतरंगशास्त्रे न धातुलोप आर्धधातुके इति प्रतिषेधे कर्तव्ये बहिरंगस्य गुणस्य असिद्धत्वात् निषेध्यस्यैव अभावात् गुणस्य निषेधः अनेन सूत्रेण कर्तुं न शक्यते इति कृत्वा गुणः अवश्यं प्रवर्तते, उपेद्धः प्रेद्धः इत्यादि रूपाणि सिद्ध्यन्त्येव इति। पूर्वं धातुः साधनेन युज्यते इति पक्षे सिद्धान्तपक्षे न कोऽपि दोषः। आर्धधातुकग्रहणं लोपविशेषणमिति पक्षे तत्र यः प्रसक्तः उपेद्धः इत्यादौ गुणनिषेधः सः वारितः। एवं इदानीं लोपविशेषणत्वपक्षे लाघवमपि वर्तते इति इदानीं निरूप्यते। लोपविशेषणत्वपक्षे अयमर्थः लभ्यते। आर्धधातुकनिमित्ते लोपे सति ये गुणवृद्धि प्राप्नुतः ते न भवतः इति सूत्रार्थः संपन्नः। वस्तुतः धातुपदं किमर्थं निविष्टम् इति एकं वारम् अस्माभिः स्मर्तव्यम्। तत्र लविता लवितुम् इत्यादौ यदि धातुपदं नास्ति तर्हि तत्रापि कस्यचन लोपस्य जायमानत्वात् तत्रापि गुणनिषेधप्रसक्तिः, तद्वारणार्थं धातुपदं निविष्टम्। अत्र धातुलोपः अथवा धात्ववयवलोपः न सम्पन्नः इति कृत्वा दोषः नास्ति इति किल अस्माभिः प्रथमतः उक्तम्। इदानीम् आर्धधातुकपदं यदा लोपविशेषणं तदा कः अर्थः सम्पन्नः? आर्धधातुकनिमित्ते धात्ववयवलोपे सति इत्यर्थः सम्पन्नः किल। इदानीं धातुपदं न निवेशनीयम्। आर्धधातुकनिमित्ते लोपे सति ये गुणवृद्धि प्राप्नुतः ते न भवतः इत्येव अर्थः वक्तुं शक्यते। अत्र यद्यपि लोपः सम्पन्नः हलन्त्यमिति सूत्रेण इत्संज्ञा ञकारस्य तस्य लोपः इति सूत्रेण लोपः सम्पन्नः, परन्तु सः लोपः आर्धधातुकनिमित्तः नास्ति। अतः आर्धधातुकनिमित्तस्य लोपस्य अजायमानत्वात् लविता लवितुमित्यादौ गुणनिषेधः न प्रवर्तते। तत्र गुणनिषेधवारणार्थं कृतं धातुग्रहणं व्यर्थमिति कृत्वा तत् न निवेशनीयमिति कृत्वा लाघवम् अस्मिन् पक्षे वर्तते। एवं द्वितीयपक्षोऽपि आर्धधातुग्रहणं गुणवृद्धिविशेषणम् इति पक्षोऽपि स्वीकर्तुं शक्यते। तस्मिन् पक्षे क्नोपयति इत्यत्र वस्तुतः अस्माभिः दोषः दत्तः प्राक्।
तदानीं कः अर्थः लभ्यते? धात्ववयवलोपे सति आर्धधातुकनिमित्ते ये गुणवृद्धिः प्राप्नुतः ते न भवतः इत्यर्थः भवति। अत्रापि लोपोऽव्योर्वलि इति सूत्रेण यकारस्य लोपः कृतः, अतः धात्ववयवलोपः सम्पन्नः, अतः आर्धधातुकनिमित्तस्य पुगन्तलघुपदस्य च इति गुणस्य निषेधः प्रवर्तेत इति दोषः उक्तः। परन्तु सः दोषः इदानीं वारयितुं शक्यते। चेले क्नोपेः इति निपातनात् अत्र गुणनिषेधः न प्रवर्तते, गुणः प्रवर्तते इति वक्तुं शक्यते। अन्यथा क्नोपेः इति सूत्रकाराणां निर्देशः असङ्गतः स्यात्। क्नोपेः इत्यत्र यकारस्य लोपानन्तरमपि सूत्रकारैः गुणः कृतः, अतः तन्निर्देशात् इदं ज्ञायते। अत्र क्नूयी धातुविषये निजनन्तरं न धातुलोप आर्धधातुके इति निषेधः न प्रवर्तते इति ज्ञायते। अतः आर्धधातुकग्रहणं गुणवृद्धिविशेषणमिति पक्षेपि न कोऽपि दोषः। न धातुलोप आर्धधातुके इति सूत्रे यङ् यक् क्य वलोपे प्रतिषेधः इति परिगणनं कर्तव्यमिति वार्तिककारैः उक्तं। नाम इदं ज्ञायते, इदं सूत्रं सर्वत्र न प्रवर्तते, किन्तु यङ्लोपे यग्लोपे क्यलोपे वलोपे एव प्रवर्तते इति वक्तव्यमिति। तत्र यङ्लोपे प्रवर्तते इत्यस्य उदाहरणं बेभिदिता इति। भिदधातोः यङ् प्रत्यये धातोः द्वित्वे अभ्यासकार्यादिषु सत्सु बेभिद्या इत्यस्मात् तृच् प्रत्यये इडागमे यस्य हलः इति सूत्रेण यङः लोपे बेभिद् इत्रु इति जाते। अत्र यङ्लोपस्य जायमानत्वात् अनेन सूत्रेण गुणनिषेधः प्रवर्तते। पुगन्तलघुपदस्य च इति सूत्रेण लघुपदगुणः न प्रवर्तते, बेभिदिता इति रूपं भवति। एवमेव मरीमृद्या इति यगन्तात् अच् प्रत्यये यस्य हलः इति सूत्रेण यङः लोपे मरीमृज् आ इति जाते। अत्रापि मृजेर्वृद्धिः इति सूत्रेण वृद्धिः प्राप्ता, सापि न भवति। अनेन सूत्रेण निषेधात् इति परिगणनस्य प्रथमं प्रयोजनं। परिगणनस्य यग्लोपे प्रयोजनम् इदानीं मया उच्यते। तत्र कुशुभक्षेपे इत्यस्मात् धातोः स्वार्धे कण्डवादिभ्यो यक् इति सूत्रेण यक् प्रत्यये अतो लोपः इति अकारलोपे कुशुभ्या इत्यस्मात् धातोः तृच् प्रत्यये इडागमे कुशुभ्या इत्रु इति जाते। यस्य हलः इति सूत्रेण यस्य लोपे कुशुभ्भु इत्रु इति जाते। पुगन्तलघुपदस्य च इति सूत्रेण लघुपदगुणः प्राप्तः, परन्तु यग्लोपे अयं निषेधः प्रवर्तते इत्युक्तत्वात् यग्लोपस्य परिगणनान्तर्भावात् अयं निषेधः अत्र प्रवर्तते, गुणवृद्धिनिषेधः प्रवर्तते, गुणो न भवति, कुशुभिता इति रूपं भवति। एवं मगधपरिवेशने इत्यस्मात् धातोः पूर्ववदेव स्वार्धे कण्डवादिभ्यो यक् इति यक् प्रत्यये अतो लोपः इति सूत्रेण अकारलोपे मगध्या इत्यस्मात् धातोः नुल् तृचौ इति सूत्रेण नुल् प्रत्यये तस्य अकादेशे यस्य हलः इति सूत्रेण लोपे मगध अका इति जाते। णित् प्रत्यय परकत्वात् अतो उपधायाः इति सूत्रेण उपधावृद्धिः प्राप्ता, परन्तु यग्लोपे गुणवृद्धिः नस्तः इति प्रकृतसूत्रे यग्लोपस्य परिगणनकरणात् अत्र
वृद्धिः न भवति, मगधकः इत्येव रूपं भवति। एवं रीत्या परिगणनस्य इदं द्वितीयं प्रयोजनम्। परिगणनस्य क्यलोपे वलोपे च प्रयोजनम् इदानीं मया प्रदर्श्यते। तत्र क्यलोपे प्रथमम् उदाहरणं समिधिता इति। समिधम् आत्मन इच्छति इत्यर्थे समिद्ध अम् इति द्वितीयान्तात् सुप आत्मनः क्यचो इति सूत्रेण क्यच् प्रत्यये क्यजन्तस्य सनाद्यन्ताधातवः इति सूत्रेण धातुसंज्ञायां सुपो धातु प्रातिपदिकयोः इति सूत्रेण सुपः लुकि समिध्या इति जाते सनाद्यन्ताधातवः इति धातुसंज्ञायाः सद्भावात् समिध्या इति क्यजन्तात् तृच् प्रत्यये इडागमे क्यस्य विभाषा इति क्यच् प्रत्ययस्य लोपे समिद्ध इत्रु इति जाते अत्रापि पुगन्तलघुपदस्य च इति सूत्रेण तृचम् आर्धधातुकप्रत्ययं निमित्तीकृत्य गुणः प्राप्तः। परन्तु क्यलोपे गुणवृद्धिः नस्तः इति परिगणनकरणात् अत्र गुणो न प्रवर्तते, समिधिता इत्येव रूपं भवति। एवं दृषदम् आत्मन इच्छति इत्यर्थे पूर्ववदेव सुपात्मनः क्यचु इति क्यच् प्रत्यये दृषद्या इति जाते एतस्मात् नुल् तृचौ सूत्रेण नुल् प्रत्यये तस्य अकादेशे क्यस्य विभाषा इति क्यचः लोपे दृषद् अका इति जाते अतो उपधायाः इति सूत्रेण उपधावृद्धिः प्राप्ता। परन्तु नधातुलोप आर्धधातुके इति सूत्रस्थाने यङ् यक्यवलोपे प्रतिषेधः इति परिगणनकरणात् अत्र अत उपधायाः इति सूत्रेण उपधावृद्धिः न भवति, किन्तु दृषदकः इत्येव रूपं भवति। एवं वलोपे प्रयोजनम् इत्यस्मिन् विषये विचार्यते। वलोपेपि गुणवृद्धि नस्तः इति परिगणनकरणात् जेरदानुः इति रूपं सिद्ध्यति। जीवधातोः जीवे रदानुः इति रदानुप्रत्यये जीव रदानु इति जाते लोपो व्योर्वलि इति सूत्रेण वकारस्य लोपे जी रदानु इति जाते अत्र सार्वधातुक अर्धधातुकयोः सूत्रेण रदानुप्रत्ययम् आर्धधातुकं निमित्तीकृत्य गुणः प्राप्तः। परन्तु वलोपे ये गुणवृद्धि प्राप्नुतः ते नस्तः इति परिगणनकरणात् अत्रापि वलोपस्य करणात् सार्वधातुक अर्धधातुकयोः सूत्रेण गुणो न भवति, जेरदानुः इत्येव रूपं भवति। एवं रीत्या यङ् यक्यवलोपे प्रतिषेधः इति यङ्लोपविषये यग्लोपविषये क्यलोपविषये वलोपविषये च अयं गुणवृद्धिप्रतिषेधः प्रवर्तते इति परिगणनं कृतम्। यङ् यक्यवलोपे प्रतिषेधः इति परिगणनेन इदं सिद्धं। यङ्लोपे यग्लोपे क्यलोपे वलोपे एव अयं गुणवृद्धिप्रतिषेधः प्रवर्तते, नान्यत्र इति। तस्य इदं प्रयोजनं वार्तिककारैः उक्तं नुम्लोपे श्रिव्यनुबन्धलोपे प्रतिषेधार्थम् इति। नुम्लोपे श्रिवि अनुबन्धलोपे च अप्रतिषेधार्थं नाम अयं गुणवृद्धिनिषेधः यथा न प्रवर्तते तादृश अर्थसिद्ध्यर्थम् इदं परिगणनम् आवश्यकम् इति वार्तिककारैः इदं प्रयोजनम् उक्तं। तत्र नुम्लोपे त्रीणि उदाहरणानि दत्तानि, तानि इदानीं वयं पश्यामः। अभाजी इति प्रथमम् उदाहरणं। तत्र भञ्जधातोः कर्मणि लकारे लुङि आत्मनेपदप्रत्यये तप्रत्यये अडागमे चिलिप्रत्यये चिलिप्रत्ययस्य चिणादेशे अभञ्ज इ त इत्यवस्थायां भञ्जेश्च चिणि इति सूत्रेण
भञ्जधातोः नुमः नकारस्य लोपे अभज् इ ता इति जाते अत्र चिणं नित्प्रत्ययं निमित्तीकृत्य अत उपधायाः इति सूत्रेण उपधावृद्धौ अभाजी ता इति जाते चिणोलुक् इति सूत्रेण तशब्दस्य लुकि अभाजी इति रूपं भवति। यदि परिगणनं न क्रियते तर्हि अत्रापि धात्ववयवलोपस्य जायमानत्वात् अत्रापि गुणवृद्धिनिषेधः प्रवर्तेत। परिगणनकरणात् अत्र वृद्धिप्रवृत्तौ न काप्यनुपपत्तिः। एवं रागः इत्यत्र रञ्जधातोः घञ् प्रत्यये घञ् च भावकरणयोः इति सूत्रेण नुमः लोपे रज् आ इति जाते अत्रापि अत उपधायाः इति सूत्रेण उपधावृद्धौ राज आ इति जाते चजोः कुहिण्यतो हि सूत्रेण कुत्वेन जकारस्य गकारे रागः इति रूपं भवति। अत्रापि परिगणनकरणादेव नाम तेषु यगादिलोपविषयेषु चतुर्ष्वेव गुणवृद्धिप्रतिषेधः प्रवर्तते इत्युक्तत्वात् अत्र अत उपधायाः इति वृद्धिप्रवृत्तौ नुम्लोपे वृद्धिप्रवृत्तौ न काप्यनुपपत्तिः रागः इति रूपं भवति। एवम् उपबर्हणम् इत्यत्र ब्रूहि धातोः नुमागमे ब्रूह इति जाते उपपूर्वकात् तस्मात् धातोः ल्युट् प्रत्यये अनादेशे उपब्रूह अना इति जाते ब्रूहेरत्यनिटि सूत्रेण नुमः लोपे उपब्रूह अना इति जाते अत्रापि पुगन्तलघुपदस्य च सूत्रेण गुणे णत्वे उपबर्हणम् इति रूपं भवति। न धातुलोप आर्धधातुके इति सूत्रे परिगणनकरणादेव अत्र नुम् लोपे गुणप्रवृत्तौ न कापि अनुपपत्तिः इति उपबर्हणम् इति रूपं सिद्धं भवति। एवं रीत्या परिगणनस्य प्रथमं प्रयोजनम् अस्मिन् पाठ्यांशे अस्माभिः ज्ञातम्। अन्यपाठ्यांशे स्त्रिव्यादिविषये यानि प्रयोजनानि दत्तानि तानि अवश्यम् अस्माभिः ज्ञायन्ते, मया अध्याप्यन्ते।